नमस्कार मित्राणि, शुभ संध्या। संस्कृत साहित्य संबंधीय प्रश्नानां संपर्के इदानीं पर्यन्तं वयं प्रथम द्वितीय तृतीय भागे वेद उपनिषद काव्य अलङ्कार पुनश्च नाटकानां संपर्के चर्चितवन्तः। साम्प्रतिकसमये वयं पुनश्च संस्कृत साहित्य संबंधीय केचन विशेष प्रश्नोत्तराणां विषये चर्चां कुर्मः एव। ये खलु शिक्षाशास्त्री प्रवेशपरीक्षार्थं सिद्धतां कुर्वन्ति तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति एव। पूर्व भागत्रयं भवन्तः ऐ बटन् मध्ये लिङ्क् वर्तते, तत्र द्रष्टुम् अर्हन्ति। संस्कृतभारतीपक्षतः भाषाबोधनवर्ग अर्थात् संस्कृतसम्भाषणवर्गस्य आयोजनं भवति वलाङ्गिरजनपदे। भवन्तः तदर्थम् इदानीमेव आन्लैन् द्वारा आवेदनं कर्तुम् अर्हन्ति, यतोहि एतस्य अन्तिमदिनाङ्कः नास्ति, पञ्चमदिनाङ्कात् एव वर्गं प्रारम्भः भविष्यति एव। अग्रे चर्चां कुर्मः एव। शिक्षाशास्त्री प्रवेशपरीक्षार्थं ये केऽपि सिद्धतां कुर्वन्ति तेषाम् आवेदनार्थम् इदानीं दिनाङ्कः प्रकाशितः एव। तेषां परीक्षा कोड् यद्भवति तदपि प्रकाशितं। CUET PG एतत् तस्य परीक्षा क्रमाङ्कः भवति। पुनश्च अत्र शिक्षाशास्त्रनिमित्तम् अपि अत्र कश्चन क्रमाङ्कः अपि अस्ति, अतः शीघ्रातिशीघ्रं भवन्तः अपि आवेदनमपि कुर्वन्तु शिक्षाशास्त्रनिमित्तम्। इदानीं प्रश्नोत्तराणां सम्पर्के चर्चां कुर्मः। प्रथमप्रश्नः अस्ति, भामिनीविलासस्य प्रणेता कः? प्रथमप्रश्नः भवति, भामिनीविलासस्य प्रणेता कः? विश्वनाथः, विद्यानाथः, चत्वारविकल्पाः सन्ति। विश्वनाथः, विद्यानाथः, जगन्नाथः, कुमारदासः। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। भवन्तः वदन्तु अत्र सम्यक् विकल्पः किं भवति। चतुर्षु विकल्पेषु सम्यक् विकल्पः किं भवति भवन्तः वक्तुम् अर्हन्ति एव। पश्यामः चेत् भामिनीविलासस्य प्रणेता भवति जगन्नाथ इति। अत्र समीचीनम् उत्तरं भवति। भामिनीविलासस्य रचनाकारः भवति जगन्नाथ। तृतीय विकल्पः भवति जगन्नाथ। बहुजनाः अपि चिन्तयन्ति अत्र समीचीनम् उत्तरं भवति जगन्नाथ इति। भामिनीविलासस्य प्रणेता कः? जगन्नाथ एव। बहुजनाः अपि विश्वनाथ इति अपि वदन्ति, किन्तु एतद् अवगच्छन्तु, साहित्यदर्पणस्य एव रचनाकारः भवति विश्वनाथकविराज इति। कदाचित् प्रश्नः अपि भवितुम् अर्हति, साहित्यदर्पणस्य रचनाकारः कः? तत्र भवन्तः वक्तुम् अर्हन्ति विश्वनाथकविराज इति। अग्रे पश्यामः एव, किन्तु भामिनीविलासस्य प्रणेता कः? जगन्नाथः इति अस्ति। भोजप्रबन्धस्य रचनाकारः कः? भोजप्रबन्धस्य रचनाकारः कः? रुद्रटः, मम्मटः, बल्लालः, विक्रमादित्यः। चत्वारि विकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। भोजप्रबन्धस्य रचनाकारः कः अस्ति? भोजप्रबन्धः। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति बल्लालः इति। अत्र समीचीनम् उत्तरं किं भवति? बल्लालः इत्येव समीचीनम् उत्तरम् अत्र भवति एव। चतुर्थविकल्पः बल्लालः इति। कदाचित् मम्मट सम्पर्कीय अपि प्रश्नः भवितुम् अर्हति एव। मम्मट कस्य रचनाकारः भवति? काव्यप्रकाश इति अस्ति यत् तस्य रचनाकारः भवति एव मम्मटः एव। काव्यादर्शस्य रचनाकारः दण्डी, काव्यप्रकाशस्य रचनाकारः भवति मम्मटः एव। भोजप्रबन्धस्य रचनाकारः बल्लालः इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। छन्दशास्त्रस्य प्रवर्तकः कः? भवन्तः जानन्ति एव छन्दशास्त्रं। छन्दशास्त्रस्य प्रवर्तक आचार्यः कः इति प्रश्नं करोति एव। कालिदासः, भोपदेवः, पिङ्गलः, गौतमः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति? छन्दशास्त्रस्य रचनाकारः अथवा प्रवर्तक आचार्यः कः? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति पिङ्गलः इति। छन्दशास्त्रस्य प्रवर्तकः भवति पिङ्गलः इति। अन्यविकल्पानां विषये पश्यन्तु। कालिदासस्य सप्तकृतयः सन्ति, यत्र महाकाव्यद्वयं कुमारसम्भवः पुनश्च रघुवंश। रूपकत्रयम् इत्युक्ते नाटकत्रयं भवति। एकं भवति अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रं, नाटकत्रयं नाम महाकाव्यद्वयम् अभवत्। नाटक पुनश्च त्रयम् अभवत्। इदानीं खण्डकाव्यद्वयम् इत्युक्ते एकं भवति मेघदूतम्, अपरमेकं नाटकं भवति ऋतुसंहारः। एतत् सप्तकृतयः अस्ति कालिदासस्य एव। तथैव गौतम इत्यस्य एव गौतमी भवति, महर्षि गौतमः, तस्य रचना भवति एव, अथवा तस्य यत् कृति भवति तद् भवति एव न्यायदर्शन। अक्षपाद गौतम अपि तस्यापि अन्य नाम अस्ति, दर्शनसम्पर्कीये ते वर्तन्ते एव। अतः अत्र सम्यक् विकल्पः भवति पिङ्गलः इति। छन्दशास्त्रस्य प्रवर्तक आचार्यः कः? पिङ्गलः। परवर्ती प्रश्नं प्रति गच्छामः। कौटल्यस्य ग्रन्थः किम् अस्ति? कौटल्यं जानन्ति ये खलु समग्र विश्वे
चाणक्यरूपेण प्रसिद्धं भवति एव। कौटिल्यस्य ग्रन्थस्य नाम किम् अस्ति? कौटिल्य इति पदस्य अर्थं किं भवति? कुटिलः इति तस्य चिन्तनं कुटिलप्रकृतेः आसीत् एव, अतः कौटिल्य इति तस्य अन्य नाम भवति एव। अत्र प्रश्नं करोति कौटिल्यस्य ग्रन्थस्य नाम किम् अस्ति? अत्र पश्यामः चेत् सम्यक् उत्तरं भवति अर्थशास्त्रं। कौटिल्यस्य ग्रन्थस्य नाम अस्ति अर्थशास्त्रम् इति। परवर्ती प्रश्नं प्रति गच्छामः। तथैव अन्य विकल्पाः तथा न सन्ति। अत्र धर्मशास्त्रं, रसशास्त्रं, तर्कशास्त्रम् एतत् तथा न आगच्छति। अतः सम्यक् अत्र भवति कश्चन महत्वपूर्ण प्रश्नः भवति, अर्थशास्त्रस्य रचनाकारः कः इति प्रश्नम् आगच्छति चेत् कौटिल्यः इति वक्तुम् अर्हन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। एतेषु कथमम् अलङ्कारशास्त्रम्? चत्वारि विकल्पाः सन्ति, तेषु चतुर्षु विकल्पेषु अलङ्कारशास्त्रं किम् अस्ति इति प्रश्नं भवति एव। गीतगोविन्दं, लटकमेलकं, वृद्धचरित्रं, शृङ्गारप्रकाशः। भवन्तः प्रश्नमेव दृष्ट्वा एव ज्ञातुम् अर्हन्ति सम्यक् विकल्पः किं भवितुम् अर्हति। विकल्पान् दृष्ट्वा एव अलङ्कार इति अस्ति, अलङ्कारसम्पर्कीय पदं किम् अस्ति एकवारं पश्यन्तु। गीतगोविन्दं तु न भवति, गीतगोविन्दं तु कृष्णस्य विषये वर्णितं भवति, भक्तकवि जयदेवस्य कृतिः अस्ति। लटकमेलकमपि नास्ति एव। पुनश्च अग्रे किमस्ति, बुद्धचरितमपि न भवति। अतः सम्यक् विकल्पः किमस्ति? सम्यक् विकल्पः अत्र भवति पञ्चमप्रश्नस्य अलङ्कारशास्त्रसम्पर्कीय ग्रन्थ एतेषु किं भवति? शृङ्गारप्रकाशः इति समीचीनविकल्पः अत्र किं भवितुम् अर्हति? शृङ्गारप्रकाशः एव अत्र एकः अलङ्कारशास्त्रमेव भवति एव। गीतगोविन्दस्य रचनाकारः कः अस्ति भवन्तः ज्ञातवन्तः? गीतगोविन्दस्य रचनाकारः भवति एव भक्तकवि जयदेवः इति। अत्र प्रश्नं भवति साहित्यशास्त्रस्य प्रसिद्धं नाम अन्तरं किम् अस्ति इति। इत्युक्ते साहित्यशास्त्रस्य अन्यं नाम किम् अस्ति इति प्रश्नं करोति एव। चत्वारि विकल्पाः सन्ति एव, अलङ्कारशास्त्रं, शब्दशास्त्रं, तर्कशास्त्रं, समाजशास्त्रं। पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति इत्युक्ते अलङ्कारशास्त्रम् इति। पुनश्च शब्दशास्त्रम् इत्युक्ते किं भवितुम् अर्हति? शब्दशास्त्रम् इति कदाचित् प्रश्नम् आगच्छति चेत् शब्दशास्त्रम् इत्युक्ते किं भवितुम् अर्हति? अत्र व्याकरणम् इति भवन्तः वक्तुम् अर्हन्ति एव। पुनश्च समाजशास्त्रम् इत्युक्ते चाणक्यस्य अर्थशास्त्रम् एव भवन्तः वक्तुम् अर्हन्ति एव। समाजशास्त्रमपि तमिळुजनाः वदन्ति एव। परवर्ती प्रश्नः अस्ति एव, हर्षविरचिता नाटिका का अस्ति? श्रीहर्षं जानन्ति एव। श्रीहर्षस्य एव कृतिषु एव अत्र पृच्छति हर्षस्य विरचिता नाटिका का अस्ति? अवन्तिसुन्दरी कथा, मालविका, रत्नावली, कादम्बरी। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। हर्षवर्धन किमर्थं हर्षवर्धनस्य एतेषु का रचना अस्ति इति प्रश्नं करोति एव। अत्र अन्यविकल्पानां विषये अपि ज्ञातव्यम् अस्ति। हर्षविरचितं रचना का अस्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति रत्नावली इति। हर्षविरचितम् अत्र रचना का भवति, नाटिका का भवति? रत्नावली इति भवति। सामान्यरूपेण हर्षस्य कृतिषु विषयेषु अपि वयं चर्चां कर्तुमपि शक्नुमः एव। तस्य बहवः कृतयः अपि सन्ति, किन्तु अत्र चर्चां कुर्मः चेत् अधिककालः अपि गमिष्यति। अन्येषां विषये अपि चर्चां कर्तुं शक्नुमः, यथा अवन्तिसुन्दरी कथा, एतत् कस्य कृतिः भवति? अवन्तिसुन्दरी कथा प्रश्नः अपि भवितुम् अर्हति। अवन्तिसुन्दरी कथा इत्यस्य रचनाकारः कः अस्ति? एतस्य रचनाकारः भवति दण्डी इति। मालविका अस्ति, मालविका इत्युक्ते मालविका अग्निमित्रम्, एतस्य रचनाकारः कः अस्ति? एतस्य रचनाकारः भवति एव कालिदासः इति। कादम्बरी इत्यस्य रचनाकारः कः भवति? कादम्बरी इत्यस्य रचनाकारः भवति बाणभट्टः एव। कादम्बरी इत्यस्य रचनाकारः भवति, किन्तु अत्र हर्षवर्धन विरचित रचना किम् अस्ति? रत्नावली इति एव सम्यक् उत्तरम् अत्र भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अनुद्दिश्य मन्दोऽपि न प्रवर्तते, अनुद्दिश्य मन्दोऽपि न प्रवर्तते, प्रयोजनम् अधिकारिणीं विषयं सम्बन्धो अयम् अस्ति। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति? भवन्तः वक्तुम् अर्हन्ति एव। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। वाक्यं पूर्णं किं भवति? प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। कारणं विना मन्दः अपि एकं किमपि विना कारणं विना कः अपि जनः किमपि न करोति। मन्द इति चोरः चोरिकार्यं करोति, किन्तु तस्य उद्देश्यं तत्र किमपि भवति एव, तस्य आवश्यकता भवति, पुनश्च प्रयोजनम् आवश्यकता अस्ति। आवश्यकम् इत्युक्ते भवति उद्देश्यं, पुनश्च आवश्यकम् इति शब्दस्य अर्थं भवति उद्देश्य एव। तस्य आवश्यकतां भवति, तत् आवश्यकतां पूरीकर्तुं तस्य उद्देश्यं धृत्वा एव स कार्यं करोति। मन्द चोरिकार्यं करोति, चोरः। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, एतद् वाक्यं पूर्णं भवति एव।
परवर्ती नवमं प्रश्नं प्रति गच्छामः, पश्यामः। साहित्यदर्पणकार मते काव्यप्रयोजनेषु अन्यतम, साहित्यदर्पणेषु एतेषु किं भवति, काव्यप्रयोजनेषु अन्यतम भवति एव। नवम प्रश्न अस्ति, समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। काव्यप्रयोजनेषु अन्यतमं मतं भवति मोक्षः इति। परवर्ती प्रश्नं गच्छामः। सुकन सुकन सुक सुकनासु उपदेशः कम् अभिप्रेत्य ग्रन्थकारेण योजितः। सुकनासु उपदेशः कम् अभिप्रेत्य ग्रन्थकारेण योजितः। तारापीडं, चंद्रपीडं, पुंडरीकं, वैश्यपायनं, वैश्यपायनं, क्षम्यतां, वैश्यपायनम् इति भवत्येव। चत्वारविकल्पाः सन्ति, तारापीडं, चंद्रपीडं, पुंडरीकं, वैश्यपायनम्, एतादृशाः चत्वारविकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सुकनोपदेशः चंद्रपीडम् उपदिश्य एव भवति। एतत् कम् उपदिश्य अस्ति, अभिप्रेत्य अस्ति, चंद्रपीडम् एव अभिप्रेत्य एव एतद् रचना भवत्येव। परवर्ती प्रश्नं प्रति गच्छामः। अश्वघोषस्य वृद्धचरितम् एकं महाकाव्यं, तस्य विरचितम् अपरं महाकाव्यं किम् अस्ति। वयं जानीमः एव पञ्चमहाकाव्यानां विषये। तेषु पञ्चमहाकाव्येषु यद्यपि अश्वघोषस्य वृद्धचरितं नागच्छति, तथापि तेनापि नाम महाकाव्यद्वयं विरचितमेव। एकं भवति महाकाव्यं वृद्धचरितम्, अन्यम् एकं महाकाव्यं किम् अस्ति इति प्रश्नं करोति एव। कुमारसम्भवं, नैषधीयचरितं, हरविजयं। समीचीनम् उत्तरम् अत्र किं भवति, भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् सौन्दरनन्दनम् एतत् किं भवति, तस्य एकं कृति भवति, अन्यम् एकं महाकाव्यं भवति। पञ्चमहाकाव्येषु के आगच्छन्ति, प्रारम्भिकसमये कुमारसम्भव, रघुवंश, नैषधीयचरितं, शिशुपालबद्धम्, अन्यमेकं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। पञ्चमहाकाव्यानि सन्ति, प्रारम्भिकसमये आगत्य एव कुमारसम्भवं, पुनश्च कालिदासस्य कृति अस्ति कुमारसम्भवं, द्वितीय आगच्छति द्वितीयम् एकं कृति भवति, तस्य एव तद्भवति रघुवंशं, पुनश्च अस्ति नैषधीयचरितं, अनन्तरं पुनश्च अस्ति शिशुपालबद्धम्। एवं प्रकारेण पञ्चमहाकाव्यानि सन्ति एव। अत्र प्रश्नं करोति, पञ्चमहाकाव्येषु एतत् न आगच्छति, किन्तु अश्वघोषस्य एकं वृद्धचरितम् अस्ति, अन्यम् एकं किम् अस्ति, अन्यमेकं तस्य महाकाव्यं भवति सौन्दर्यनन्दनम् इति। अन्यं महाकाव्यम् एकं किम् अस्ति, सौन्दर्यं नन्दनम् इति। तथैव अग्रे पश्यामः एव। पञ्चमहाकाव्येषु मुक्तः रघुवंश, कुमारसम्भव, किरीटार्जुनीयं, शिशुपालबद्धं, नैषधीयचरितं। परवर्ती प्रश्नं प्रति गच्छामः। अद्रुतरसस्य स्थायीभावो अस्ति, अद्रुतरसस्य स्थायीभावः किम् अस्ति इति प्रश्नं करोति एव। क्रोधः, उत्साहः, रतिः, विस्मयः। समीचीनम् उत्तरं किं भवितुम् अर्हति, भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति अद्रुतरसस्य स्थायीभावो अस्ति विस्मयः इति। परवर्ती प्रश्नं पृच्छामः। नाट्यशास्त्रस्य अभिनवभारती नाट्यकारः कः। नाट्यशास्त्रस्य अभिनवभारती नाट्यकारः कः। कुमारगुप्तः, आनन्दवर्धनः, अभिनवगुप्तः, विष्णुशर्मा। समीचीनम् उत्तरं किं भवितुम् अर्हति, भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति इत्युक्ते चतुर्थविकल्पः विष्णुशर्मा इति। प्रश्नमस्ति एव, नाट्यशास्त्रस्य अभिनवभारती नाट्यकारः कः अस्ति इत्युक्ते, क्षम्यताम्, अभिनवगुप्त, विष्णुशर्मा नास्ति, अभिनवगुप्तः एव एतस्य नाट्यकारस्य एव अभिनवभारती भवति एव, क्षम्यताम्। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्दश प्रश्नः अस्ति, गाथा सप्तशती केन रचिता। चतुर्दश प्रश्नः भवति एव, गाथा सप्तशती केन विरचिता। वाणभट्टेन, शातवाहनेन, विक्रमेण, बिल्हणेन। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति, भवन्तः वक्तुम् अर्हन्ति एव। गाथा सप्तशती केन विरचितम् इति प्रश्नम् अत्र करोति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति शातवाहनेन। शातवाहनस्य एव कृतिः भवति गाथा सप्तशती इति। अन्यविकल्पानां विषये भवन्तः चर्चयितुम् अर्हन्ति एव। बाणभट्टस्य कृतिः किम् अस्ति, तस्य कृतित्रयं भवति। एकं भवति हर्षचरितं, पुनश्च प्रसिद्धकृतिः भवति तद्वर्तते एव कादम्बरी, अन्यमेकम् अस्ति चण्डीशतकम्। एतत् त्रयं कृतित्रयमेव बाणभट्टस्य भवति एव, कादम्बरी, चण्डीशतकं, पुनश्च हर्षचरित्रम्। तथैव एव गाथा सप्तशती केन विरचितं, शातवाहनेन विरचितमेव। परवर्ती प्रश्नः अस्ति पञ्चदश प्रश्नः। प्रतिकूलताम् उपगतैः विधो विफलत्वम् एति बहुसाधनता इति पद्यं कस्य अलङ्कारस्य उदाहरणम् अस्ति।
प्रतिकूलताम् उपगते हि विधौ विफलतुम् एति बहु साधनता इति पद्यं कस्य अलङ्कारस्य उदाहरणम् अस्ति? उपमायाः, उत्प्रेक्ष्यायाः, श्लेषस्य, वक्रोक्तेः। एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हन्ति? भवन्तः वक्तुम् अर्हन्ति एव। अत्र एतद् पद्यं भवति श्लेष अलङ्कारस्य इति। एतत् पद्यं कुतः गृहीतः अस्ति? श्लेष अलङ्कारात् एव गृहीतः भवति एव। परवर्ती प्रश्न अस्ति वक्रोक्ति द्विधा प्रसिद्धा, एका श्लेष वक्रोक्ति अपरा एका का? यद् वक्रोक्ति अलङ्कार अस्ति तद् अलङ्कार किम् अस्ति? प्रसिद्धं भवति। एकं किम् अस्ति? श्लेष वक्रोक्ति इति भवति। अन्यम् एकम् अलङ्कारं किम् अस्ति? एतद् भवन्तः वक्तुम् अर्हन्ति। चत्वारि विकल्पाः सन्ति। अश्लेष वक्रोक्ति, पुनश्च काकु वक्रोक्ति। अत्र समीचीनं विकल्पं भवति काकु वक्रोक्ति इति। यथा प्रश्न कदाचित् अपि भिन्न रूपेण अपि सम्भवितुम् अर्हति एव। वक्रोक्ति द्विधा भवति, एका काकु वक्रोक्ति अस्ति, अपरम् एकं का अस्ति, तत्र भवन्तः वक्तुम् अर्हन्ति। अन्यम् एकं भवति श्लेष वक्रोक्ति इति। परवर्ती प्रश्नं प्रति गच्छामः। अभिज्ञानशाकुन्तलं कालिदासस्य प्रसिद्धा कृतिः अस्ति, प्रसिद्धं नाटकम् अस्ति। यत्र नाम वक्तुं शक्नुमः यत् नाटकं नाम नैकया भाषया एव अनुवादिता अपि अस्ति। प्रश्नः अस्ति अभिज्ञानशाकुन्तलात् एव। अभिज्ञानशाकुन्तले अलङ्कारसङ्ख्या का अस्ति? अभिज्ञानशाकुन्तले कति अलङ्काराः सन्ति, प्रयुक्ताः सन्ति? सम्यक् विकल्पः अत्र सप्त अलङ्कारः इति भवति एव। परवर्ती प्रश्नः अस्ति शकुन्तलयाः दुष्यन्तेन सह पुनर्मेलनम् एकस्य ऋषेः आश्रमे भवति। सः ऋषिः कः? भवन्तः जानन्ति एव। अन्तिमं सोपाने किं भवति? शकुन्तलयाः पुनः मेलनं भवति कस्य? तत्र नृपः अथवा नायकः भवति दुष्यन्तः, तेन सह भवति। उभयोः मेलनविषये उभयोः मेलनम् एकस्य ऋषेः एव आश्रमे भवति एव। सः ऋषिः कः भवति? कण्वः, मारीचि, जाबालि, गौतमः। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति? भवन्तः भन्ति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति मारीचि इति। ऋषि मारीचेः आश्रमे एव एतयोः मेलनम् एव भवति एव। तत्र एकं विशालकथा अपि अस्ति। तत्र तस्य पुत्रः यद् भवति सर्वधन्मनः, तेन सह अपि वार्तालापः भवति, तस्य जन्मविषये अपि चर्चा भवति। एतत् सर्वमेव तत्र उल्लिखितं भवति एव। परवर्ती प्रश्नः अस्ति अलङ्काराणां मिश्रणेन द्वौ अलङ्कारौ भवतु, तौ कौ? द्वयोः अलङ्कारयोः मेलनेन एकं नूतन अलङ्कारस्य सृष्टिः भवति। तद् अलङ्कारः किम् अस्ति? उपमा रूपके, विशेष उक्ति विभावने, अन्वयो उपगमे उपमा, संसृष्टि संस्करी। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति संसृष्टि संस्करी इति अलङ्कारः एव सृष्टिः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। त्रिवग्र साधनं नाट्यम् इति कस्य उक्ति? त्रिवग्र साधनं त्रिवग्र नाट्यम् इति कस्य उक्ति? अग्निपुराणस्य, विष्णुपुराणस्य, श्रीमद्भागवतस्य, भावप्रकाशस्य। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति? भवन्तः अपि वक्तुम् अर्हन्ति एव। त्रिवग्र साधनं नाट्यम् इति कस्य उक्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति अग्निपुराणस्य इति। एतद् उक्तिः भवति अग्निपुराणस्य एव एतद् उक्तिः एव, अथवा एषा उक्तिः भवति एव। क्षम्यताम्, अग्रे परवर्ती प्रश्नं प्रति गच्छामः। काव्य अल्पाश्च ये केचित् गीता कन्या खिलामि च शब्दमूर्ति धरस्येति विष्णु अंश महात्मनः इति उक्ति कुत्र अस्ति? अत्र पुराण संदर्भात् एव प्रश्नः आगच्छति। काव्य अल्पाश्च ये केचित् गीता कान्खिलानि च शब्दमूर्ति धरश्चेति विष्णोरंश महात्मनः। एतद् वाक्यं कुत्र अस्ति? अग्निपुराणे, विष्णुपुराणे, स्कन्धपुराणे, शिवपुराणे। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति? भवन्तः वक्तुम् अर्हन्ति एव। पश्यामः चेत् एतद् वाक्यं भवति अग्निपुराणात्। एतद् वाक्यं कुत्र उल्लिखितः अस्ति? अग्निपुराणे एव उल्लिखितः अस्ति एव। परवर्ती प्रश्नः अस्ति रस अभिव्यक्तिवादस्य प्रणेता कः आचार्यः? रस अभिव्यक्तिवादस्य प्रणेता कः आचार्यः? श्री शङ्कः, भट्टनायकः, अभिनवगुप्तः, विश्वनाथः। समीचीनम् उत्तरं किं भवितुम् अर्हति? भवन्तः वक्तुम् अर्हन्ति एव। रस अभिव्यक्तिवादस्य प्रणेता भवति अभिनवगुप्तः। अत्र समीचीनम् उत्तरं किं भवति? अभिनवगुप्त एव अत्र भवति रस अभिव्यक्तिवादस्य एव प्रणेता। परवर्ती प्रश्नः अस्ति यत्र रसः अलङ्कार रूपेण कस्यचित् वाक्यस्य अर्थस्य शोभा वर्धयति तत्र किं भवति? रीतिः, रसवाद अलङ्कारः, चित्रम्।
चत्वारविकल्पाः सन्ति एव। समीचीनम् उत्तरं किं भवितुम् अर्हति भवन्तः अपि वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् यत्र रस अलङ्काररूपेण कस्यचित् वाक्यस्य अर्थं शोभां वर्धयति, प्रश्नं करोति तत्र किं भवति इति पश्यामः चेत् तत्र चित्रं भवति इति सम्यक् विकल्पः भवति। परवर्ती प्रश्नः अस्ति, बृहत्संहितायाः रचनाकारः कः अस्ति? बृहत्संहिता भवन्तः जानन्ति एव। एतस्य बृहत्संहितायाः रचनाकारः कः अस्ति? वराहमिहिरः, आर्यभट्टः, गूढान्यः, धन्वन्तरी। धन्वन्तरी एव जानन्तु, एतद् भवन्ति आयुर्वेद यद्भवति तस्य एव रचनाकार अथवा आयुर्वेद आचार्यः एव भवति धन्वन्तरी एव। वराहमिहिरः भवति ज्योतिषशास्त्रम्, आर्यभट्टः शून्यस्य एव प्रणेता भवति आर्यभट्टः, अत्र समीचीनं विकल्पः भवति गूढान्यः एव। बृहत्संहितायाः रचनाकारः अस्ति एव गूढान्यः इति। परवर्ती प्रश्नः अस्ति, अभिहित अन्ववादान्वितौ अभिधानवादो आविष्कृतो केषां? वैयाकरणानां, साहित्यिकानां, वेदान्तीनां, मीमांसकानां। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः अपि अत्र वक्तुम् अर्हन्ति एव। पश्यामः चेत् अत्र समीचीनं विकल्पं भवति, एतद् उक्ति भवति मीमांसिकानाम् एव एतद् उक्ति वर्तते एव। परवर्ती प्रश्नं प्रति गच्छामः। अभिधावृत्ति मातृका केन रचिता? महिमभट्टेन, मुकुलभट्टेन, मम्मटभट्टेन, बाणभट्टेन। बाणभट्टस्य न भवति, यतोहि बाणभट्टस्य कृतित्रयं वयं जानीमः एव, चर्चामपि कृतवन्तः। हर्षचरितं पुनश्च चण्डीशतकं, कादम्बरी, एतत् त्रयं तस्य कृतिः भवति, अतः बाणभट्ट भवितुं न अर्हति एव। पुनश्च मम्मटस्य किमस्ति? तस्य काव्यदर्शं तु दण्डिनः भवति एव, काव्यप्रकाशमेव मम्मटस्य भवति, अतः मम्मटः भवितुं न अर्हति। अत्र प्रश्नं करोति, अभिधावृत्ति मातृकायाः एतस्य रचनाकारः कः अस्ति? पश्यामः चेत् अत्र समीचीन उत्तरं भवति मुकुलभट्टेन इति। एतस्य रचनाकारः कः अस्ति? मुकुलभट्टः इति। अभिधावृत्ति मातृका केन रचिता? मुकुलभट्टेन विरचिता एव। यशस्ति तलकचम्पूकस्य कृतिः? यशस्ति लकचम्पूकस्य कृतिः भट्टनारायणस्य, सोमदेवस्य, वेङ्कटाद्वैरेः, त्रिविक्रमभट्टस्य। त्रिविक्रमभट्टस्य किं भवति? त्रिविक्रमभट्टस्य कृतिः भवति नलचम्पू इति। अत्र पश्यामः चेत् यशस्ति तलकचम्पू कस्य कृतिः अस्ति? सोमदेवस्य इति भवति एव। अग्रे पश्यामः, पुनश्च परवर्ती प्रश्नं प्रति गच्छामः। इदम् अस्ति रत्नाकर विरचितं महाकाव्यम्। एतेषु रत्नाकरेण विरचितं काव्यम् अथवा महाकाव्यं किम् अस्ति? वृद्धचरितं, सेतुबन्धं, जानकीविलासं, हरविजयम्। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति भवन्तः अपि वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव हरविजयम्। इदमस्ति रत्नाकरस्य विरचितं महाकाव्यं किमस्ति? हरविजयमेव। रत्नाकरेण विरचितम् एकं महाकाव्यं भवति एव। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। पुनश्च परवर्ती प्रश्नं पश्यामः। हरविजयं भवति रत्नाकरेण विरचितं महाकाव्यं। पञ्चमहाकाव्यं कदाचित् प्रश्नः भवितुम् अर्हति, तस्मिन् विषये अपि चर्चां कृतवन्तः। परवर्ती प्रश्नं पश्यन्तु। विक्रमाङ्कदेव विरचितं कः रचितवान्? कल्हणः, मकः, विल्हणः, मातृगुप्तः। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति विक्रमाङ्कदेव विरचितम् एतद् भवति बिल्हणः एव। एतस्य रचनाकारः भवति बिल्हणः। परवर्ती प्रश्नः अस्ति अमूरशतकम् अस्ति। अमूरशतकं भवन्तः जानन्ति। अमूरशतकस्य रचनाकारः कः अस्ति? यत् कथाकाव्यं क्षम्यताम्, अत्र प्रश्नं करोति अमूरशतकम् एकं किम् अस्ति इति। अमूरशतकविषये न पृच्छति, प्रश्नं करोति अमूरशतकम् एकं किम् अस्ति? कथाकाव्यं, मुक्तकाव्यं, नाटकं, चम्पू। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अमूरकाव्यम् एकं किम् अस्ति एतस्मिन् विषये भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति अमूरशतकम् एकं भवति मुक्तककाव्यमेव। तदेकं मुक्तककाव्यं भवति अमूरशतकम्। परवर्ती प्रश्नः अस्ति चण्डीशतकम् अस्य कृति मयूरभट्टस्य। चण्डीशतकम् अस्य कृति मयूरभट्टस्य, बाणभट्टस्य, शङ्कराचार्यस्य, कर्णपुरस्य। शङ्कराचार्यस्य कृति भवन्तः जानन्ति एव। शङ्कराचार्यस्य कृति भवति एव अद्वैतवेदान्त। वेदान्तस्य वेदान्तदर्शनस्य कश्चन भागः भवति अद्वैतवेदान्त, तस्य रचना एव भवति शङ्कराचार्य इति। तथैव चण्डीशतकं कस्य कृति भवति? बाणभट्टस्य एव। बाणभट्टस्य कृतित्रयं भवति। एकं भवति कादम्बरी, द्वितीयमस्ति एव काव्यदर्शं,
पुनश्च अन्यमेकं भवति एव चण्डीशतकं। काव्यप्रकाशमिति आगच्छति चेत् तत्र भवन्तः मम्मटः इति लेखितुं पारयन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रथमकथाकारस्य सुबन्धु इयम् अस्ति कृति। सुबन्धुः सामान्यरूपेण प्रश्नं पश्यामः चेत् सुबन्धुः का कृतिः अस्ति इति प्रश्नं करोति एव। चत्वारि विकल्पाः सन्ति। बाष्पदत्ता, द्वितीय अस्ति प्रतिज्ञयोगन्धनारायणम्, अग्रे अस्ति दशकुमारचरितं, शिवराजविजयम्। समीचीनम् उत्तरम् अत्र किं भवितुमर्हति भवन्तः वक्तुम् अर्हन्ति एव। बाष्पदत्ता, प्रतिज्ञयोगन्धनारायण, दशकुमारचरितं। दशकुमारचरितं भवति दण्डिनः कृति, अतः अयं विकल्पः न भविष्यति एव। दशकुमारचरितं कदाचित् प्रश्नम् आगच्छति दण्डिनः का कृतयः सन्ति चेत् दशकुमारचरितम्, अवन्तिसुन्दरी कथा, पुनश्च काव्यादर्शम्, एतत् त्रयं भवति एव। पुनश्च अग्रे अस्ति किं प्रतिज्ञयोगन्धनारायणम्। एतत् कस्य कृति भवति? एतत् कृति भवति भासस्यैव। भासस्य 13 नाटकानि सन्ति, त्रेषु एतत् नाटकं भवति प्रतिज्ञयोगन्धनारायण, अतः अयं विकल्पः अपि न भवति एव। अतः सुबन्धुः का कृति भवितुमर्हति पश्यामः चेत् अत्र समीचीनविकल्पः भवति बाष्पदत्ता इति। परवर्ती प्रश्नं प्रति गच्छामः। आनन्दबृन्दावनचम्पू कस्य कृति? पूर्वं वयं चर्चां कृतवन्तः। नलचम्पू कस्य कृति आसीत्? त्रिविक्रमभट्टस्य। तथैव आनन्दबृन्दावनचम्पू कस्य कृति भवति? रूपगोस्वामिनः, जीवगोस्वामिनः, रघुनाथदासस्य, कर्णपुरस्य। समीचीनं विकल्पं किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। पश्यामः चेत् आनन्दबृन्दावनचम्पू कस्य कृति भवति? कर्णपुरस्य एव कृति भवति एव। अग्रिमं प्रश्नं प्रति गच्छामः। विश्वगुणादर्शचम्पू ग्रन्थे वर्णितम् अस्ति। विश्वगुणादर्शचम्पू चम्पू मध्ये किं वर्णितम् अस्ति? कृष्णकथा, रामकथा, विविध तीर्थानां विषये, शिवमहात्म्य महत्व विषये। समीचीनम् उत्तरं किं भवितुमर्हति भवन्तः अपि वक्तुं शक्नुवन्ति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति एव। विविध तीर्थानां विषये अत्र वर्णितः एव भवति एव। परवर्ती प्रश्नः अस्ति। अत्र तु विकल्पद्वयमपि विलुप्तः एव। मृच्छकटिकस्य नायिका एका का अस्ति? भवन्तः जानन्ति एव मृच्छकटिकं। मृच्छकटिकस्य नायिका का भवति इति प्रश्नम् अत्र करोति एव। मृच्छकटिकस्य नायिका का अस्ति इति प्रश्नम् अत्र भवति एव। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति मृच्छकटिकस्य नायिका का अस्ति? वेश्या भवति एव। प्रश्नः अपि कदाचित् एवमपि भवितुमर्हति। मृच्छकटिकस्य रचनाकारः कः भवति? मृच्छकटिकस्य रचनाकारः शूद्रकः भवति एव। अग्रे गच्छामः। परवर्ती प्रश्नं पश्यामः। अनर्घराघवस्य रचयिता कः? अनर्घराघवस्य रचयिता कः? राजशेखरः, कृष्णमिश्रः, मुरारी, शक्तिभद्रः। समीचीनम् उत्तरं किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। अनर्घराघवस्य रचनाकारः भवति मुरारी एव। मुरारी द्वारा विरचितम् एव भवति अनर्घराघवम् इति। अतः समीचीनविकल्पः अत्र भवति एव मुरारी इति। इदं नास्ति नाटकम्। चत्वारि विकल्पाः सन्ति, तेषु किम् एकं नाटकं नास्ति? नर्घराघवं, गीतगोविन्दं, प्रसन्नराघवं, बालभारतम्। एतेषु किम् एकं नाटकं नास्ति इति प्रश्नं करोति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव गीतगोविन्दम्। एतदेकं गीतकाव्यं भवति एव। गीतकाव्यं भवति गीतकाव्यं, यस्य गीतगोविन्दम् एकं गीतकाव्यम् अस्ति, यस्य रचनाकारः भवति भक्तकविजयदेवः। अतः समीचीनविकल्पः अत्र भवति गीतगोविन्दम्। गीतगोविन्दम् एकं नाटकं न भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। ध्वनि अनुमाने अन्तर्भवति इति सिद्धान्तो कस्य? ध्वनि अनुमाने अन्तर्भवति इति सिद्धान्तः कस्य भवति? बापनस्य, रुट्टरस्य, महिमभट्टस्य, अभिनवगुप्तस्य। समीचीनम् उत्तरम् अत्र किं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव महिमभट्टस्य। ध्वनि अनुमाने अन्तर्भवति इति सिद्धान्तः महिमभट्टस्य एव भवति। तथैव परवर्ती प्रश्नं प्रति गच्छामः। हितोपदेशस्य रचयिता कः? हितोपदेशं भवन्तः जानन्ति। हितोपदेशस्य रचनाकारः कः भवति? विष्णुशर्मा, नारायणः, चाणक्यः, सोमदेवः। पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति? हितोपदेशस्य रचनाकारः कः अस्ति? हितोपदेशस्य रचनाकारः भवति नारायणः एव। विष्णुशर्मणः पञ्चतन्त्रं, चाणक्यस्य अर्थशास्त्रम्। अतः भवन्तः अपि वक्तुं शक्नुवन्ति एव। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति? नारायणः इति। एतस्य हितोपदेशस्य रचनाकारः कः अस्ति? नारायणः एव भवति एव। कदाचित् प्रश्नः अपि भवितुम् अर्हति एव। पञ्चतन्त्रस्य रचनाकारः कः अस्ति? पञ्चतन्त्रस्य रचनाकारः भवति एव विष्णुशर्मा। तथैव अन्यमेकमपि पश्यामः चेत् पण्डितनारायणस्य इतोपि एकमस्ति हितोपदेश। तथैव
सोमदेश चाणक्यस्य किमस्ति अर्थशास्त्रं भवति, चाणक्यस्य रचना किमस्ति अर्थशास्त्रमेव भवति एव। तथैव सोमदेवस्य किमस्ति एतदपि ज्ञातव्यमस्ति, सोमदेवस्य रचना भवति कथाश्रितसागरः। अस्तु एकवारं पुनश्च श्रावयामि। प्रत्येकस्य विष्णुशर्मा भवति पञ्चतन्त्रस्य, नारायण भवति हितोपदेशस्य, चाणक्य भवति अर्थशास्त्रस्य, सोमदेव कथाश्रितसागरस्य एव रचनाकारः भवति एव। परवर्ती यथा अन्तिमं प्रश्नं पश्यन्तु। पञ्चरात्रम् अस्ति कस्य नाटकं? पञ्चरात्रम् एतत् कस्य नाटकं, कस्य कृति एकं भवति? भरतमुनेः, कालिदासः, भासस्य, जगन्नाथस्य। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव भासस्य एव। पञ्चरात्रं यद् भवति भासस्य एकम् एतत् नाटकं भवति एव। अत्र समीचीनम् उत्तरं भवति भासस्य इति। भासस्य कति नाटकानि सन्ति इत्युक्ते 13 नाटकानि सन्ति, तेषु एकं नाटकं भवति पञ्चरात्रम् इति। भरतमुनेः नाट्यशास्त्रस्य रचनाकार, कालिदासस्य 3 नाटकानि सन्ति, किन्तु 3 नाटकेषु एतत् न आगच्छति। अतः भासस्य नाटकं भवति पञ्चरात्रम् इति। एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं 40 प्रश्नानां विषये चर्चां कृतवन्तः मित्राणि। पुनश्च मिलामः अग्रिमसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः।